देवताभ्यः नमः स्वाहा। बुधाय नमः स्वाहा। गुरुदेवताभ्यः नमः स्वाहा। शुक्रदेवताभ्यः नमः स्वाहा। शनिश्चराय नमः स्वाहा। ॐ राहुवे नमः स्वाहा। ॐ केतवे नमः स्वाहा। इष्टदेवताभ्यः नमः स्वाहा। कुलदेवताभ्यः नमः स्वाहा। ग्रामदेवताभ्यः नमः स्वाहा। सामने से ॐ श्री सीतारामाय नमः स्वाहा। ॐ नमो भगवते वासुदेवाय नमः स्वाहा। ॐ श्री बद्रीनाथाय नमः स्वाहा। ॐ गंगोत्री मैया नमः स्वाहा। जमुनोत्री मैया नमः स्वाहा। ॐ केदारनाथाय नमः स्वाहा। ॐ बद्रीनाथाय नमः स्वाहा। पशुपतिनाथाय नमः स्वाहा। ॐ श्री रामेश्वर धामाय नमः स्वाहा। ॐ मीनाक्षी मैया नमः स्वाहा। ॐ चारों धाम देवताभ्यः नमः स्वाहा। ॐ गुरु नारायण महत्ताय नमभ्यः नमः स्वाहा। ॐ गंग्याय नमः स्वाहा। जमुनाय नमः स्वाहा। सदाशक्त्याय नमः स्वाहा। लक्ष्मीनारायणाभ्यः नमः स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ शारदाय नमः स्वाहा। ॐ अग्निदेवताभ्यः नमः स्वाहा। सर्वदेभ्यो भद्रेभ्यो नमः स्वाहा। हो गया।